शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। व्यासं वसिष्ठनप्तारं शक्तिपौत्रमगल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभ विष्णवे। ओम नमो विष्णवे प्रभ विष्णवे। श्री वैशंपायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरशान्तनवं पुनरेवाप्य भाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तकं कमर्चन्त प्राप्नुयेर्मानवा शुभं। को धर्म सर्वधर्माणां भवतः परमो मदः किं जपन्मुच्यते जन्तु जन्म संसार बन्धनात्। श्री भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषस्तदतोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायान् स्तुवन् नमस्यं च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूत भवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मदः यद्भक्त्या पुण्डरीकाक्षं स्तवरच्चे नरः सदा। परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मंगलानां च मंगलम् दैवतं दैवतानां च भूतानां योग्ययप्पिदा यदा सर्वाणि भूतानि भवन्त्यादि युगाकमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोक प्रधानस्य जगन्नाथस्य भूपते विष्णुनाम सहस्रमे शृणु पाप भयावहम्। यानि नामानि गौण्यानि विख्यातानि महात्मनः ऋषिभिः परिकीर्तानि तानि वक्ष्यामि भूतये। ऋषिनाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तदा देवो भगवान् देवकीसुतः अमृतां शुद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसाम हृदयं तस्य शान्त्यर्थे विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूप दैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्री विष्णु दिव्य सहस्रनाम स्तोत्र महामन्त्रस्य श्री वेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्री महाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतां शुद्भवो भानुरिति बीजं देवकी नन्दन सृष्टिरिति शक्तिः उत्पवः शोभनो देव इति परमो मन्त्रः शङ्खप्लुतनन्दकी चक्रीति कीलकं शार्ङ्गदण्डगदाधर इत्यस्तरं तदङ्गवाणि रक्षोप्य इति नेत्रं त्रिसामसामक सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धः श्री विश्वरूप इति ध्यानं श्री महाविष्णु प्रीत्यर्थे सहस्रनाम जपे विनियोगः ध्यानम्। क्षीरोदन्वत् प्रदेश शुचिमणि विलसत् सैकतेर्मौक्तिकानां माला क्लुप्तासनस्तस्फटिकमणि निभैर्मौक्तिकैर्मण्डिताङ्गः शुप्रैरप्रैरदप्रैरुपरि विरचितैर्मुक्त पीयूष वर्षैः आनन्दिना पुनीय तरिनलिन कदा शङ्खबाणीर्मुकुन्दः भूपादव्यस्य नाभिर्वेदसुरनीलचन्द्र सूर्यौ च नेत्रे कर्णावाशा शिरत्योर्मुखमपि दहनो यस्य वास्तेयमप्तिः अंधस्तं यस्य विश्वं सुरनर कगकोकोगि गन्धर्व दैत्यैः चित्रं रं रं यदितं त्रिभुवनभूषं विष्णुमीशं नमामि। ओम नमो भगवते वासुदेवाय।